हरिः ओं नमः सूर्याय। इदानीं भवतां समक्षं यः खलु पाठः निर्धारितः वर्तते सूर्यसिद्धान्तग्रन्थम् अवलम्ब्य भगणसमीक्षा इति सर्वं मया स्फुटीक्रियते। अयि भो छात्राः मित्राणिश्च, अस्य पाठस्य के उद्देश्याः सन्ति, कथम् एतस्य अध्ययनम् अस्माभिः कर्तव्यं, कानि उद्देश्यानि वा सन्ति, कः खलु लक्ष्यः भवति इति सर्वं यदि अस्माभिः विचार्यते तर्हि प्राथम्येन यदागम्यते तत् भवति अंकज्ञाने वयं सर्वेपि दक्षाः भविष्यन्ति। कथम अंकपरम्परा अस्माकं शास्त्रे प्रतिपादिता वर्तते, कथं च ज्योतिषशास्त्रे शब्दमाध्यमेन अंकज्ञानं प्रतिपादितं वर्तते, एतत् सर्वमपि सारल्येन ज्ञातुं शक्यते। यतोहि आदौ एव मध्यमाधिकारे भगणसमीक्षा इत्यस्मिन् पाठे भगणानां या प्रक्रिया प्रतिपादिता वर्तते, यच्च संख्याज्ञानम् अस्माकं शास्त्रेषु निबद्धं वर्तते, तत् सर्वमपि स्फुटीकरणे वयं सर्वेपि दक्षाः भविष्यन्ति। यः खलु अन्यः यद् खलु अन्यम् उद्देश्यं वर्तते तद्वर्तते वेदपरम्परायाः महत्त्वावबोधे निपुणः भविष्यति। यः अयं पाठः तावत् पठिष्यति, येन च अस्य पाठस्य अध्ययनं तावत् क्रियते, तेन वेदपरम्परायाः कथं स्वरूपं भवति इति, वेदपरम्परा कथम् अस्माकं शास्त्रे गृहीतमिति, तस्य स्वरूपं च कथं प्रतिपादितं वर्तते, यतोहि या भगणप्रक्रिया प्रतिपादिता वर्तते, भगणमानं च यत् अस्माकं शास्त्रे प्रतिपादितं वर्तते, तस्य समुचितम् अपि मन्ये तावत् प्रयोगं यदि अस्माभिः विचार्यते चेत् किं भवति, पौष्णान्ते भगणः स्मृतः, अयं सामान्य अर्थः भवति भगणपदवाच्यस्य। अर्थात् अश्वितः आरभ्य रेवत्यन्तं यावत् कोऽपि ग्रहः यदा भ्रमति अर्थस्य पूर्तिं मेति, तदा तस्यैको भगणः अस्माभिः परिकल्पितं वर्तते। शास्त्रेषु भगणपदस्य नक्षत्राणां समूहेपि प्रयोगं कृतं वर्तते। प्रयोगम् अवलम्ब्य यदि विचार्यते चेत् भ अर्थात् राशिः अपि अस्माकं शास्त्रे गृह्यते, एवं च भपदेन नक्षत्रम् अपि गृह्यते। अर्थात् एकस्मात् एव नक्षत्रादारभ्य अन्तिम नक्षत्रं यावत् यः परिपूर्तिकालः स तु भगणपदवाच्यो भवति इति। एवं च मेषादितः आरभ्य मीनान्तं यावत् यत् स्वरूपं भवति तत् अपि भगणपदवाच्यं भवति। अनेन पदेन अनेन प्रकारेण शीघ्रगः तान्यथाल्पेन कालेन महताल्पगः एवमेव पौष्णान्ते भगणः स्मृतः अस्माकं शास्त्रेषु निबद्धं वर्तते। भगणस्वरूप विषये यदि अस्माभिः विचार्यते चेत् किं भवति, वस्तुतः ज्योतिषशास्त्रे ग्रहगणना मुख्यरूपेण प्रतिपादितं वर्तते। यत्र विषयाः सन्ति ते सर्वेपि ग्रहगणनाम् आधारीकृत्य एव वर्णिताः सन्ति। अनेन प्रकारेण यदि ग्रहगणना अस्माभिः क्रियते चेत् ग्रहाणां गणना केन रीत्या कर्तुं शक्यते, कथं च एतस्य स्वरूपं भवति, एतत् सर्वमपि एतेषां सर्वेषां विषयाणामपि यद् मूलं वर्तते तत्तु वर्तते भगणज्ञानम् इति। भगणज्ञाने वयं सर्वेपि दक्षाः केन प्रकारेण भवितुं शक्नुवन्ति, कथं च एतस्य स्वरूपम् अस्माकं शास्त्रे समायाति। एवं यदि भगणज्ञानं न भवति तदा मध्यमग्रहाणां ज्ञानम् अनुपातिक गणितस्य ज्ञानं च अस्माभिः न कदापि कर्तुं शक्यते। यः खलु अनुपातः अस्माकं शास्त्रे त्रैराशिक अनुपातः परिगणितं वर्तते, तस्य स्वरूपं च येन प्रकारेण लीलावती प्रभृति ग्रन्थेषु प्रतिपादितं वर्तते, तत्र यदि त्रैराशिक मध्ये एकस्याः राश्याः ज्ञानम् अस्माभिः न क्रियते तदा यः तृतीयः राशि भवति तस्य ज्ञानं कदापि न भवितुम् अर्हति। अर्थात् यदि कल्पकुदिनैः कल्पभगणः तदा हरगणैः किमिति, अन्यरीत्या मध्यम ग्रहाणां साधनम् अस्माकं शास्त्रे प्रतिपादितं वर्तते। परन्तु यदि भगणज्ञानं न स्यात् तर्हि तस्य गमनादिकं तस्य गत्यादि स्वरूपं यत् वर्तते अस्माभिः न कदापि परिकल्पयितुं शक्यते। इदानीं भगणज्ञानम् आवश्यकं मत्वा एव आचार्येण तत्र आदौ एव मध्यमाधिकारे एव इदं निवेशितम् इति मन्ये तावत्। अनेन प्रकारेण यदि भगणज्ञानम् अस्माभिः न क्रियते
चेत ग्रहाणां स्थिति ज्ञानं समुचितं न ज्ञातुं शक्यते। यदि भगण ज्ञाने यद् वैशिष्ट्यं वर्तते एवं नास्ति यत् केवल राशीणामेव ज्ञानम् अस्माकं शास्त्रे निबद्धं वर्तते, अपितु राशिषु कीदृशः भेदः वर्तते, के खलु अवान्तर भेदः सन्ति, कानि च लक्षणानि तेषां सन्ति, सर्वम् अपि सारल्येन प्रतिपादितं वर्तते। अर्थात् विकलानां कलाषष्ट्या तत्षष्ट्या भाग उच्यते। अनया रीत्या यदि विचार्यते चेत् किं भवति, एकस्मिन् राशौ 30 अंशाः समुत्पद्यन्ते। एकैकस्यापि अंशस्य कलात्मको विभागः वर्तते, एकस्याः कलायाः तावत् विकलात्मको विभागः वर्तते। अनेन प्रतिविकला सहित लघु अवयवानां कालखण्डानां ज्ञानम् अपि अस्माकं शास्त्रे निबद्धं वर्तते। जया रीत्या जया परम्परया वा भगण ज्ञानम् अस्माभिः सारल्येन कर्तुं शक्यते। अयि भो मित्राणि, यदि अत्र विचार्यते अस्माभिः यद् भगणस्वरूपम् अस्माकं सूर्य सिद्धान्ते ग्रन्थे प्रतिपादितं वर्तते, तत्र आदौ एव विचारः क्रियते यत् त्रयः भगणः प्रमुखरूपेण शास्त्रेषु गृहीताः सन्ति। सामान्य भगणः, शीघ्रोच भगणः, मंदोच भगणः, पात भगणश्च। अनेन प्रकारेण स्पष्टाधिकार स्वयमेव आचार्येण उच्यते, शीघ्र मंदोच पाताख्या ग्रहाणां गति हेतव। अर्थात ग्रहाणां गतौ के हेतवः सन्ति, के एतादृशाः सन्ति जे प्रभावयन्ति, केषां प्रभावं तावत् ग्रहोपरि भवति, येन माध्यमेन ग्रहाणां ज्ञानम् अस्माभिः कर्तुं शक्यते। एतत् सर्वम् अपि विचारणीयं भवति। अयं खलु विचारणीयः यः पक्षः भवति यद् भगणज्ञानं, तत्तु सामान्यरूपेण ग्रहाणां गमनादिकं यद् भवति, यस्य आवृत्तिश्च भवति, तदेव ज्ञानं सामान्य भगण रूपेण शास्त्रे सुनिबद्धं वर्तते। एवमेव शीघ्रोच भगणः अपि पठिताः सन्ति। शीघ्रोच भगणः येन प्रकारेण अस्माकं शास्त्रे प्रतिपादिताः सन्ति, तथैव मंदोच भगणः एवं च पात भगणः अपि। यदि शीघ्रोचस्य ज्ञानं क्रियते तर्हि वेधेन एतस्य ज्ञानम् अस्माभिः कर्तुं शक्यते। शीघ्र मंदाख्य प्रतिवृत्ति भगणं गम्यमानाः ये खलु अस्माकं ग्रहाः सन्ति, ते शीघ्रांत फल परम शीघ्रांत फलज्या तुल्य व्यासार्धेन निर्मितं यद् वृत्तं भवति, तत्र शीघ्र नीचोच वृत्तं भवति। तत्र अनुपातेन अस्माभिः ग्रहाणां संसाधनं क्रियते। तेषां भगणां कीदृशः स्वरूपं भवति, कथं तेषाम् आवृत्तिः भवति, ग्रहाः शीघ्रोचः खलु ग्रहरूपेण अस्माकं शास्त्रे परिगणितः वर्तते, येषां स्वरूपं च परिगणितं वर्तते। एतस्य ज्ञानं समुचितं केन प्रकारेण वा कर्तुं शक्यते। इदं शीघ्रोच भगणे सर्वेपि विषयाः निबद्धाः सन्ति। एवमेव मंदोच मध्ये मंद प्रतिवृत्ते भ्रमणशीलानां ग्रहाणां मंदान्त तुल्य व्यासार्धेन निर्मितं यद् वृत्तं भवति, तत्तु मंद नीचोच वृत्तं भवति। तस्मिन् वृत्ते कीदृशः ग्रहाः परिभ्रमणं कुर्वन्ति, केन च तेषाम् आवृत्तिः भवति, एतत् सर्वम् अपि तत्रैव निबद्धम् इति वर्तते। एवं अन्यः यः खलु वर्तते स्तु पातभगणः, अर्थात् पातानां विलोमा गतिः तत्र भवत्येव। एवं च क्रांतिमण्डलेन ग्रहाणां यः संपातः खलु भवति तद् पातवाच्यो भवति। तद् पात संबंधेन तेषां पातानाम् अपि प्रचलनं वाम गत्या भवत्येव। शास्त्रेषु एतादृशी परंपरा एतादृशं लक्षणं च प्रतिपादितं वर्तते। तेषाम् आवृत्तिः कथं भवति, तेषां गमनादिकं कियत् वारं यावत् भवति, कथं तेषां भगणानां ज्ञानं वा अस्माभिः कर्तुं शक्यते, एतत् सर्वम् अपि अस्माकं सूर्यसिद्धान्ते प्रतिपादितं वर्तते। यदि विचार्यते चेत् सर्वेषां ग्रहाणां सामान्य भगणः, शीघ्रोच भगणः, मंदोच भगणः, पात भगणाश्च पठिताः सन्ति। इदानीं भवतां समक्षं तावत् ये खलु अस्माकं शास्त्रे भगणः पठिताः सन्ति, ते सर्वेपि मया उपस्थाप्यन्ते। इदानीं भवतां समक्षं यत् स्वरूपं च अस्माकं शास्त्रेषु प्रतिपादितं वर्तते, तत् सर्वप्रथमम् उपस्थापयामि तावत्।
जुगे सूर्यज्ञ शुक्राणाम ख चतुष्क्रदारणवः कुजार्की गुरुशीघ्राणाम भगणः पूर्वयायिनाम इंदोरसाग्नित्रित्रिषु सप्तभूधर्मार्गणः दस्त्रयष्ट सांकाक्षी लोचनानि कुजस्यतु बुध शीघ्रस्य शून्यर्तो खाद्रित्यंक नगेन्दवः बृहस्पते खदस्राक्षी वेद षड्वहनयस्तथा शीत शीघ्रस्य षष्ठ सप्तत्री जमासी ख भूधरः शनिर्भुजंग खटक पंचरस वेद निशाकरः चंद्रोच्चस्याग्निशून्याश्वी वसु परवर्णवः युगे वामं पातस्य वस्वाग्नि जमाश्री शिखिदस्रकः भानाम अष्टाक्षि वस्वाद्रि त्रिद्विद्वयष्ट सरेन्दवः पश्यन्तु तावत् तत् केन प्रकारेण अंक ज्ञानम या अंक ज्ञाने संबंधिता जा परंपरा वर्तते ज्योतिष शास्त्रे सा केन प्रकारेण निबद्धा वर्तते। श्लोकेस्मिन् तावत् एकस्मिन् युगे सूर्यज्ञ शुक्राणां कियत् तावत् भ्रमणं भवति अंक माध्यमेन अत्र प्रतिपादितं वर्तते। एवमेव ये शीघ्रगामिनः ग्रहाः सन्ति शीघ्रोचेन अपकृष्टाः सन्तः स्वगतौ विशिष्टगतित्वम् उपयान्ति तेषां भगणाः कीदृशाः सन्ति अत्र अंक माध्यमेन सर्वमपि सारल्येन प्रतिपादितं वर्तते। अयि भो मित्राणि इदानीं भगणज्ञाने या परंपरा आचार्येण गृहीता तत्तु अविस्मरणीया वर्तते अचिन्तनीया वर्तते। कथमिति एतस्य ज्ञानं सारल्येन न कर्तुं शक्यते। एकेन पुरुषेण शतायु वर्षात्मकेन जीवितेन कालेन समेषां ग्रहाणां भगण ज्ञानं भगणानां यः वैशिष्ट्यं तावत् भवति उपपत्ति गाने जे हेतवः सन्ति तेषां ज्ञानं न सारल्येन कर्तुं शक्यते। अतो अस्मादेव कारणात् कया रीत्या इदानीं शीघ्रमन्दोचपाताख्या ग्रहाणां गति हेतवः अनेन क्रमेण यदि अस्माभिः विचार्यते चेत् किं भवति अत्र सामान्य भगणः प्रतिपादितः सन्ति एवं च मंदोच भगणः शीघ्रोच भगणः पात भगणाश्च। सामान्य भगणस्य ज्ञाने यदि उपपत्तौ अस्माभिः दृश्यते यत् एतस्य उपपत्तिः कीदृशी भवति कथं च एतस्य ज्ञानम् आचार्यैः कृतम् इति तर्हि प्रतिदिनम् अस्माभिः ग्रहाणाम् अवलोकनम् अवश्यमेव कर्तव्यम्। जे खलु मंदतरा गतयः सन्ति तेषां ज्ञानम् अस्माभिः सारल्येन न कर्तुं शक्यते। परञ्च जे शीघ्रगतिका ग्रहाः सन्ति तेषां भगण ज्ञानं मन्ये तावत् किञ्चिद् कालान्तरम् अवश्यमेव ज्ञातुं शक्यते। यथा चन्द्रस्य ज्ञानं रविर्ज्ञानं वा रविर्ज्ञानं प्रतिदिनम् अस्माभिः क्रियते। एवं च अश्विनादितः आरभ्य रेवत्यन्तं यावत् रविगमनं भवत्येव एकस्मिन् सौरवर्षे। तर्हि एकस्मिन् सौरवर्षे जे खलु सामन्दिवसाः सन्ति तेषु सामन्दिवसेषु एकस्य भगणस्य सम्पूर्तिः भवतीति। यदि तेषां विभाजनं दिवसमध्ये क्रियते चेत् गतितुल्य अन्तरं प्रतिदिनम् उपजायते। अनेन क्रमेण किं भवति यदि एक सामन्दिनैः ग्रहगतितुल्यन्तरम् उत्पद्यते चेत् युगीय सामन्दिवसैः किमिति तर्हि युगीय भगणः समायान्ति। अनेन प्रकारेण सूर्यस्य ज्ञानं सारल्येन अस्माभिः कर्तुं शक्यते यत् कथं भगणः एतावत् परिमितः परिकल्पितः स्वीकृताश्च सन्ति। अनेनैव प्रकारेण यदि चन्द्रस्य विचारः अस्माभिः क्रियते कथं चन्द्रस्य भगणज्ञानम् अनेन प्रकारेण प्रतिपादितं वर्तते तर्हि प्रतिदिन दर्शनवशात् तत्रापि अनुपातः अस्माभिः क्रियते। यदि एतावता कालेन एतावत् गतितुल्य अन्तरम् अस्माभिः प्राप्यते चेत् एतावान् सामन्दिने किमिति एतैः सामन्दिवसैः किमिति अनेन प्रकारेण चन्द्रभगणः अपि उपजायन्ते। चन्द्रभगणज्ञानम् अपि अस्माभिः सारल्येन कर्तुं शक्यते। अत्र यः खलु प्रतिपादितः वर्तते तत्तु यथा रवेः भगणं गृहीतं वर्तते तथैव किं भवति तावत् युगे सूर्यज्ञ शुक्राणाम् अर्थात् त्रयाणामपि ज्ञानं तत्रैव तेनैव माध्यमेन रवेः भगण माध्यमेनैव कर्तुं शक्यते। अर्थात्
बुध शुक्रौ अनुचरायु व्रजन्तौ एवं शास्त्रकारेण प्रतिपादितं वर्तते। अर्थात येन प्रकारेण रविर्गमनं भवति, येन प्रकारेण रवेः परिपूर्ति भवति, तथैव बुध शुक्रयोः अपि भवत्येव। अतस्मादेव कारणात् रविभगण तुल्यम् एव तेषां मानं गृहीतम् आचार्येण। एवं च उपपत्तौ अनेनैव क्रमेण यदि अस्माभिः विचार्यते चेत् अन्येषाम् अपि बृहस्पति बुध शुक्र शनि प्रभृति ग्रहाणां ज्ञानं कर्तुं शक्यते, परन्तु तत्र कुत्रचित् औस्थल्यं भजते तावत्, यतोहि शनेः गति अल्पीयसी एव भवति। यदि तं गतिम् आधारीकृत्य अस्माभिः प्रतिदिनं वेदेन तेषां ज्ञानं कर्तुं शक्यते, कर्तुं प्रयासः वा अस्माभिः क्रियते चेत् बहु अल्पीयसी एव अन्तरं भजते। अल्प अंतरवशात् तेषां भगणज्ञानम् अस्माभिः न कर्तुं शक्यते। कथं? येषां ग्रहाणां गति महतिर्भवति ते भगण परिपूर्तिः शीघ्रतया एव कुर्वन्ति, येषां खलु गतिः अल्पीयसी एव भवति ते भगणानां परिपूर्तिकालः बहुकालावधि पूर्वकम् एव कुर्वन्ति स्म, कुर्वन्ति च। अत्र यदि विचार्यते चेत् किं भवति, ये स्वल्पगतिका ग्रहाः तेषां परिपूर्ति महत्कालीन भवति, अतः तेषां भगणमानं स्तोकम् एव भवति, अल्पम् एव भवति, अल्पीयसी एव भवति। एवं च येषां ग्रहाणां गति शीघ्र महती भवति, अर्थात् शीघ्रगतिका ये ग्रहाः सन्ति तेषां परिपूर्तिकालः भगणकालश्च बृहद् भवति। यदा पश्यन्तु अत्र यथा चन्द्रमसः भगणज्ञानं प्रतिपादितं वर्तते तथा सूर्यस्य नास्ति, एवमेव यथा सूर्यस्य भगणज्ञानं प्रतिपादितं वर्तते तथा शनेः गुरोः नास्ति। अत्र या युक्तिः प्रतिपादिता वर्तते, अत्र यद् कारणम् अस्माकं शास्त्रे सुनिबद्धं वर्तते तत्तु इदमेव परिकल्पितं वर्तते यत्तु यद्यपि योजनात्मकमानेन सर्वेऽपि ग्रहाः तुल्यगतिकाः एव गच्छन्ति, समागतस्तु योजनैः नभः सदां सदा भवेत्, कलादिकल्पना वृत्तात् मृदुद्युता च सा स्मृता, अनेन प्रकारेण भास्करेण चर्चा कृता। स्वयमेव सिद्धान्तकारेण अपि कृता। कालेन महताल्पगः शीघ्रगः तान्यथाल्पेन कालेन महताल्पगः, अस्य अभिप्रायोऽपि तदेव भवत्येव। एवं च यः श्लोकः मया भवतां पुरस्तात् तावत् उपस्थापितः पठितश्च तस्य स्वरूपं सामान्य भगणे भवत्येव। एवं च पातज्ञानेऽपि प्रतिपादितं शास्त्रकारेण। न केवलं ग्रहाणाम् एव भगणज्ञानम् अस्माकं शास्त्रेषु निबद्धं वर्तते, अपि तु भ्रमणां नक्षत्राणाम् अपि भ्रमणं भवत्येव। तेषां भ्रमणं कथं भवति, कियत् कालं तेषां भगण परिपूर्तिकालश्च भवति, एतत् सर्वम् अपि प्रतिपादितं वर्तते अस्माकं शास्त्रे। इदानीं ये मन्दोच भगणाः सन्ति, ग्रहाणां पात भगणाश्च सन्ति, तेषां कीदृशी स्थितिः भवति, कियच्च संख्या भवति, कथं तेषां ज्ञानं च अस्माभिः कर्तुं शक्यते, प्रसङ्गेऽस्मिन् आचार्यः स्वयमेव वदति तावत् यत् कीदृशमस्य स्वरूपं भवति। पश्यन्तु तावत् प्राग्गतिः सूर्यमन्दस्य कल्पे सप्ताष्टवह्नयः कौजस्य वेदखयमा बौधस्याष्टर्तुवह्नयः खरन्ध्राणि जैवस्य शौक्रस्यार्थगुणेशवः गोग्नयः शनिमन्दस्य पातानाम् अथ वामतः मनुदस्रास्तु कौजस्य बौधस्याष्टाष्टसागरः कृताद्रिचन्द्राजैवस्य त्रिखाङ्काश्च तथा भृगुः शनिपातस्य भगणः कल्पे यमरसर्तवः भगणः पूर्वमेवात्र पुरोक्ता चन्द्रो च पातयोः अधिमासो न रात्र्यक्ष चान्द्र न सावन वासरः एते सहस्रगुणितः कल्पे शूरभगणादयः। प्रसङ्गेऽस्मिन् भवन्तः सर्वेपि पश्यन्तु तावत् ये मन्दोचाः सन्ति तेऽपि ग्रहसदृशाः एव परिभ्रमणं कुर्वन्ति। वस्तुतः मन्दोच पदं ग्रहरूपेण अस्माकं शास्त्रे स्वीकृतं वर्तते, तथैव शीघ्रोचमपि एवमेव पातमपि। कथं? सामान्य गतिका
भ्रमणशीला ग्रहाः स्वकीय पथि वैचित्र्यं गतिम् एति प्राप्नोति इत्यन्वयः। कथमिति? तत्र सामान्य गत्या गमनशीलो यः ग्रहः भवति तान् ग्रहान् तादृशान् ग्रहान् शीघ्रोचम् अपि प्रेरयति, मंदोचम् अपि प्रेरयति, आकर्षति च। तद आकर्षणवशात् तेषां प्रेरणया च गतौ विभिन्नता उत्पद्यते, तावत् गति वैचित्र्यं च उत्पद्यते। गति वैचित्र्यवशात् तेषां सामान्य गतौ किमपि अंतरं भजते। अतः कियत् अंतरं भवति, कथम एतस्य अंतरम् आनीयते, एतत् ज्ञानं विना कम प्रभावयति, तावत् कीदृशं तस्य स्वरूपं भवति। अतस्मात् एव कारणात् आचार्येण शीघ्रोचस्यापि भगणः पठितः, मंदोचस्यापि भगणः पठितः, एवं च पातस्यापि भगणः पठितः। अत्र मंदोच भगणः पठिताः सन्ति। मंदोच ज्ञानं बहु अल्पीयसी एव भवति। मंदोचानाम् अस्माकं शास्त्रे यदन्तरं गृह्यते अल्पीयसी एव अन्तरं भवति। वर्षं यावत् एकम् एव मानं भवत्येव प्रायशः। एवं च यदि पातानां विचारः अस्माभिः क्रियते, ये वाम गतिकाः सन्ति, येषां गमनं तावत् विलोम गतिना भवति, विलोम गत्या ते गच्छन्ति, तेषां समेषाम् अपि भगणज्ञानम् अत्र शास्त्रकारेण प्रतिपादितं वर्तते। तत्रापि यदि अनुपातः अस्माभिः क्रियते किं भवति, एतावद्भिः सामान्यदिवस्यैः यदि मंदोचस्य एक भगणः तर्हि युगकिदिनैः किमिति। अनेन प्रकारेण एकस्मिन् युगे कीदृशाः तेषां भगणः सन्ति, मंदोचानां भगणः के सन्ति, एतत् सर्वमपि सारल्येन प्रतिपादितं वर्तते। यदि अस्माभिः अनुपातः क्रियते मध्यम ग्रहणानानायनं, तदा मंदोच वशात् मंदोचानां भवति, शीघ्रोच वशात् च शीघ्र ग्रहणं ज्ञानं च क्रियते। एवमेव सामान्य भगण वशात् सामान्य अर्थात मध्यम ग्रहणं ज्ञानम् अस्माभिः क्रियते। जो यथा जुग कुदिनैः यदि जुग कुदिनैः जुग भगणः प्राप्नुवन्ति, एवं च यदि जुग कुदिनैः जुग भगणः प्राप्नुवन्ति तर्हि अभीष्ट कुदिनैः किमिति। अनया रीत्या अस्माभिः ग्रहणं संसाधनं क्रियते। आचार्येण अत्र वस्तुतः सूर्य सिद्धांत ग्रंथे सर्वेपि भगणः युगीय भगणः एव पठिताः सन्ति। आचार्येण उच्यते तावत् यदि कल्पे भवताम् एतस्य ज्ञानं कर्तुं शक्यते, पश्यन्तु तावत् कीदृशं स्वरूपम् अस्माकं शास्त्रे मंदोच भगणानां प्रतिपादितं वर्तते। तत्र यदि विचारः क्रियते अस्माभिः चेत् भवति मंदोचानां भ्रमणं वस्तुतः वर्षे नैव एकम् एव प्राप्यते। महदन्तरं तत्र नोत्पद्यते, ईषदन्तरम् एव अस्माभिः प्राप्यते। अतएव तदन्तरवशात् वर्षस्यादौ यद् मंदोचमानम् अस्माभिः संसाध्यते, तया एव तेन मंदोचेन वर्षपर्यन्तं यावत् ग्रहगणना अस्माभिः कर्तुं शक्यते। यतो हि बहु ईषदेव अन्तरम् अस्माभिः सम्प्राप्यते। एवमेव यदि एतस्य ज्ञानम् अस्माभिः क्रियते चेत् एतस्य ज्ञानं कथम् आचार्येण कृतम् इति विषये यदि विचार्यते चेत् एवं प्राप्यते यत् कुट्टकादि प्रभृति गणित क्रियया तैः इदं मानं संसाधितम् अस्ति। यतो हि यः अल्पायुषः पुरुषः भवति तेन पुरुषेण इदं ज्ञानं सर्वथा न कर्तुं शक्यते। यत् कथं मंदोचस्य अन्तरम् उत्पद्यते, इदम् अन्तरं कथं जातं, कया रीत्या एतस्य ज्ञानं वा कर्तुं शक्यते, प्रत्यक्षतया अस्य विषयस्य तावत् अवबोधो अस्माभिः न कर्तुं शक्यते। अतस्मादेव कारणात् मन्ये तावत् एतस्य ज्ञानं महर्षिभिः केन प्रकारेण कृतं, तत्र यदि गणित क्रियया अस्माभिः किमपि विचार्यते चेत् आगच्छति यत् कूटक गणित प्रक्रियया एतस्य ज्ञानं कृतं वर्तते, कृतम् आसीद् वा। इदानीं भवतां पुरस्तात् तावत् यत् स्वरूपं च भगणस्य अस्माकम् अस्य पाठस्य समागतं वर्तते, तत् सर्वम् अपि पश्यन्तु तावत् चक्रेऽस्मिन् कीदृशं स्वरूपं भवति। सूर्यस्य के भगणः सन्ति, पूर्वगत्या गच्छन्तः
इमे सर्वेपि ग्रहाः कीदृशाः तत्र भगण परिपूर्तिं प्राप्नुवन्ति गच्छन्ति वा एतत् सर्वम् अपि भवतां पुरस्तत् तावत् मया उपस्थाप्यन्ते। अत्र सूर्यस्य पूर्वाभिमुख गत्या गमनशील भगणः पठिताः सन्ति, एवमेव चन्द्रमसः भौमस्य बुधस्य गुरोः शुक्रस्य शनेः भगणः पठिताः सन्ति। न केवलं सामान्य भगणः एव अत्र उल्लिखिताः सन्ति, अपि च सूर्यमन्दोच भगणः, चन्द्रोच भगणः, भौमस्य मन्दोच भगणः, बुधमन्दोच भगणः, गुरोः मन्दोच भगणः, शुक्रमन्दोच भगणः, शनेः मन्दोच भगणाश्च पठिताः सन्ति। एवमेव क्रमेण शीघ्रोच भगणः अपि चक्रेऽस्मिन् निबद्धाः सन्ति। एवं विलोम गतिकाः ये खलु पाताः सन्ति तेषाम् अपि अत्र विचारः शास्त्रकारेण कृतम् इति। तद् यथा यथा चन्द्रस्य पातः परञ्च यदन्तरं समायाति तत्र तु पातानां विलोम गति अर्थात् पश्चिमाभिमुख गत्या पातानां गमनम् अस्माकं शास्त्रेषु स्वीकृतं वर्तते। एवं बुधस्य पातः, गुरुपातः, शुक्रपातः, शनि प्रभृतयः पातानां चर्चा शास्त्रकारेण अत्र कृतं वर्तते। अंकज्ञाने किमपि वैशिष्ट्यम् अत्रैव अस्माभिः प्राप्यते। अंकज्ञाने शब्दमाध्यमेन अस्माकं शास्त्रे अंकज्ञानं प्रतिपादितं वर्तते। एतादृशी परम्परा बहु प्राचीना वर्तते। प्राचीनकालिकी इयं परम्परा वर्तते यत् ऋतुपदेन किम् अवगम्यते, अक्षपदेन किम् अवगम्यते, भूपदेन किम् अवगम्यते। ज्योतिषशास्त्रे इदं वैशिष्ट्यं वर्तते यत् शब्दमाध्यमेन अंकज्ञानं प्रतिपादितं वर्तते। तया एव रीत्या तया अंकज्ञानपरम्परया एव सर्वमपि गणितं सौकर्येण तावत् सौलभ्येन अस्माभिः ज्ञातुं शक्यते। यदि अंक शब्दानां ज्ञानं न स्यात् तर्हि अंकज्ञानं कदापि यत्र न कर्तुं शक्यते। अतोस्मादेव कारणात् रसपदेन षड् गृह्यते, एवं च इषुपदेन पञ्च गृह्यते, बाणपदेन पञ्च गृह्यते, अक्षिपदेन द्वयम् अधिगम्यते, भोपदेन एकम् अवगम्यते। एतस्य वैशिष्ट्यं जगति यावत् यथा प्रतिपादितं वर्तते तथैव अस्माकं शास्त्रेषु सुरक्षितम् अपि वर्तते। यथा रविपदेन किम् अवगम्यते तावत्, भूपदेन किम् अवगम्यते, एवं सर्वम् अपि अस्माकं शास्त्रेषु निबद्धं वर्तते। अयि भूमित्राणि, ये खलु भगणाः अस्माकं पाठे निर्धारिताः सन्ति ते सर्वेपि एतादृशाः एव सन्ति। तेषां विभाजनं सामान्य भगण, शीघ्रोच भगण, मन्दोच भगण, पात भगण माध्यमेनैव अस्माभिः कर्तुं शक्यते। इदानीं भवतां समक्षम् अस्य पाठस्य या सारांशिका वर्तते, यच्च वैशिष्ट्यं वर्तते, कथम् एतस्य ज्ञानम् अस्माभिः कर्तव्यम्, अस्य पाठस्य कः खलु सारः वर्तते। यदि एतस्योपरि अस्माभिः विचारः क्रियते चेत् अस्य स्वरूपम् इत्थं जायते। पश्यन्तु, अत्र सैद्धान्तिक विषये भगणानां महत्वपूर्णं स्थानं वर्तते। भगण ज्ञानं विना ग्रह स्पष्टीकरणं न संभाव्यते। सूक्ष्म विश्लेषणेन भगणः कालगत्योः परस्पर सापेक्षत्व बोधकः भवति। यतो हि शीघ्रगतिकः ग्रहः स्वल्पकालेन, मंदगतिकः ग्रहः अधिककालेन एक भगणचक्रं भ्रमति। प्रत्यक्ष युक्ति प्रमाणाभ्यां भगणमान साधनं भवितुं शक्यते। सृष्ट्यादि काले ब्रह्मणा रेवत्यंत बिंदौ स्वस्व कक्षायां ग्रहाः स्थापिताः। एवं भगणपदेन असिन्नादितः आरभ्य रेवत्यन्तं यावत् एकः भगणः जायते। ग्रहाः स्वशीघ्रोच्च स्थानानि मंदोच्च स्थानानि च पूर्वाभिमुख गत्या गच्छन्तः स्व भगणान् पूरयन्ति। एवमेव विपरीत गतिकः पातः अपि प्रत्यगमनेन स्वकीयं भगणं परिपूर्तिम् एति। ग्रह भगण, ग्रह शीघ्रोच भगणः, चंद्रोच पात भगणाश्च
जुगाभिप्रायिकाः पठिताः सन्ति, परञ्च एतेषां यद् वैशिष्ट्यं वर्तते तद् वर्तते यत् ग्रहमन्दोचानां पातानां शीघ्रो प्रभृतिमानानां च ज्ञानं पाठेऽस्मिन् सारल्येन अस्माभिः कर्तुं शक्यते। अनेनैव क्रमेण अस्य पाठस्य तावत् सारांशिका उपजायते। अत्र भवद्भिः पाठेऽस्मिन् यद् अधीतं भगवतस्वरूपं तत् सर्वमपि सारल्येन मया उपस्थापितं। तावत् अत्रैव विरम्यते। धन्यवादाः भवन्तः सर्वेपि।